प्रजापतये स्वाहा। इदं प्रजापतये। Ini apa kawan? ॐ प्रजापतये स्वाहा। इदं नमः। ॐ नारायणाय स्वाहा। इदं नमः। ॐ गोविन्दाय स्वाहा। इदं नमः। ॐ माधवाय स्वाहा। इदं नमः। ॐ श्रीमन्मधुसूदनाय स्वाहा। इदं नमः। हरि ॐ सर्वसतिराय स्वाहा। इदं नमः। ॐ स्वस्ति पुन्नाय स्वाहा। इदं नमः। ॐ उत्तिष्ठ पुरुषाय स्वाहा। इदं नमः। ॐ भूर्भुवः स्वाहा। श्रीमन्महापुरुषाय स्वाहा। इदं नमः। हरिः ॐ पुण्यहांग पुण्यहांग ॐ पुण्यहांग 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 अगर पकाओ पुण्यहांग पुण्यहांग ब्राह्मण शुभं होतु शांति होतु पूर्ण भवतु मंगलं भवतु हो। नागस्य गोत्रेण श्रीमन्दैतारिदासस्य स्वः ग्रामस्य कल्याण हेतवे स्व विश्व कल्याण हेतभिः जतः वट महापुरुषा पूजा समय होम जप तप सिद्धिमस्तु सिद्धिरस्तु सिद्धिरस्तु। हरिः ॐ। हरि ओम। ओम गणनाथा गणपति हवामहि प्रणनाथा प्रियपति हवामहि निधिनाथा निधिपति हवामहि वस्व मम ओम भूर्भुवः इधर पकड़े ओम भूर्भुवः स्वाहा गणपतिभ्यः स्वाहा। इदं नमः। ओम भूर्भुवः स्वाहा गणपतिभ्यः स्वाहा। इदं नमः। ओम भूर्भुवः स्वाहा गणपतिभ्यः स्वाहा। इदं नमः। हरि ओम। ओम वरुणस्य पवनमसि वरुणस्य समसि वरुणस्य समसि ओम वरुणाय स्वाहा। इदं नमः। ओम भूर्भुवः वरुणाय स्वाहा। इदं नमः। ओम भूर्भुवः आकृतिः निरुचनुट ओम भूर्भुवः नवग्रहभ्यः स्वाहा। इदं नमः। ओम नवग्रहभ्यः स्वाहा। इदं नमः। ओम भूर्भुवः नवग्रहभ्यः स्वाहा। इदं नमः। राधारविन्द्र हवामहि ओम भूर्भुवः स्वाहा दशदिवलाय स्वाहा। इदं नमः। ओम भूर्भुवः दशदिक्पालाभ्यः स्वाहा। इदं नमः। ओम भूर्भुवः दशदिक्पालाय स्वाहा। इदं नमः। ओम भूर्भुवः ग्रामस्थानस्य नमः रूपसकपटायिनी स्थानकमलदिति सदा मंगलकारिणीः। ठाकुरानी बना ठाकुरानी बुढ़ी जागुलाय देवीभ्यः स्वाहा। इदं नमः। ओम भूर्भुवः ग्रामदेवते स्वाहा। इदं नमः। ओम भूर्भुवः ग्रामदेवते स्वाहा। इदं नमः। ओम भूर्भुवः ग्रामदेवते स्वाहा। इदं नमः। ततपदं विष्णु परमपद सदापजित सुधिय दिव्य ओम भूर्भुवः विष्णुभ्यः स्वाहा। इदं नमः। ओम भूर्भुवः विष्णुभ्यः स्वाहा। इदं नमः। ओम भूर्भुवः ब्रह्मणे स्वाहा। इदं नमः। ओम भूर्भुवः ब्रह्मणे स्वाहा। इदं नमः। ओम भूर्भुवः स्वाहा ओम भूर्भुवः स्वाहा ब्रह्मणदेवाय स्वाहा। इदं नमः। ओम त्र्यम्बकं ददामये सुगन्धिं पुष्टिवर्धनं उर्वारुकमिमोदनाथमुत्रमुख्यममृतं स्वाहा। इदं नमः शिवाय महारुद्राय नमः। ओम नमः शिवाय महारुद्राय महादेवाय स्वाहा। इदं नमः। ओम भूर्भुवः उमाकान्तसुराय स्वाहा। इदं नमः। ओम भूर्भुवः उमाकान्तसुराय स्वाहा। इदं नमः। ओम भूर्भुवः उमाकान्तसुराय स्वाहा। इदं नमः। हरिः ओम। ओम भूर्भुवः स्वाहा वटमहापुरुषाय स्वाहा। इदं नमः। ओम भूर्भुवः वटमहापुरुषाय स्वाहा। इदं नमः। ओम भूर्भुवः वटमपुरुषाय स्वाहा। इदं नमः। ओम भूर्भुवः वटपुरुषाय स्वाहा। इदं नमः। ओम क्लीं कृष्णाय गोविन्दवल्लभाय गोविन्दाय स्वाहा। इदं कृष्णाय नमः। ओम क्लीं कृष्णाय गोविन्दवल्लभाय गोविन्दाय स्वाहा। इदं श्रीकृष्णाय नमः। ओम क्लीं कृष्णाय गोविन्दवल्लभाय गोविन्दाय स्वाहा। इदं श्रीकृष्णाय नमः। ओं भूर्भुवस्सु जगन्नाथाय स्वाहा इदं नमः। ओं भूर्भुवस्सु बलदेवाय स्वाहा इदं नमः। ओं भूर्भुवस्सु सुभद्रादेवीभ्यो स्वाहा सुभद्रादेवीभ्यो नमः। ओं भूर्भुवस्सु सुदर्शनाय स्वाहा इदं नमः। हरि ओं। ओं भूर्भुवस्सुः हुं हनुमन्ताय स्वाहा इदं हुं हनुमन्ताय। ओं भूर्भुवस्सुः हुं हनुमन्ताय स्वाहा इदं हुं हनुमन्ताय। ओं भूर्भुवस्सुः रामचन्द्राय स्वाहा इदं रामचन्द्राय। ओं भूर्भुवस्सुः रामचन्द्र सपरिवाराय स्वाहा इदं सपरिवाराय नमः। ओं भूर्भुवस्सुः वटमहापुरुषाय स्वाहा इदं वटमहापुरुषाय। ओं भूर्भुवस्सुः वटमहापुरुषाय स्वाहा इदं वटमहापुरुषाय नमः। ओं भूर्भुवस्सुः वटमहापुरुषाय स्वाहा इदं नमः। हरि ओं। हस्ते ध्यानपुष्पं ध्यायति। ओं सुदीप्तं काञ्चनं जटामुकुटजज्ञसुगर्वा जज्ञानजज्ञकन्दमयकन्तदेवतानि रोमाणि रोमाणि महापुरुषाय ते चरणारविन्दम्। ओं भूर्भुवस्सुः अग्निस्वरूपाय महापुरुषाय यज्ञपुरुषाय तव चरणारविन्दजुगले सभक्ति चन्दनपुष्पं समर्पयामि। नमस्कार करोमि। हरि ओं। ओं नमो भगवते वासुदेवाय स्वाहा इदं नमः। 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 ओं अग्निविलपुरोहितं यज्ञवासुदेवमुदितं ततमतमः। ओं ऋग्वेदाय स्वाहा इदं ऋग्वेदाय नमः। ईशे तद्दोस्तवयोस्तदेवी प्रवर्तते। ओं चतुर्वेदाय स्वाहा इदं नमः। ओं ईशे तद्दोस्तवयोस्तदेवी धातुयानि हर्ता सजीवैः। ओं सामवेदाय स्वाहा इदं नमः। ओं अथर्ववेदाय स्वाहा इदं नमः। आग्राय सर्वदेवाय धूपाय गृहीतं दीप। ओं चन्द्रमनसजातसूर्योदय सहस्रायुचप्तानजः मुखादुदाय सञ्जगपति सञ्जगतं वहीनां महादेवं गृहाण परमेश्वराय नमो नमः। ओं भूर्भुवः स्वः वटमहापुरुषाय ब्रह्मागणाय धूपं स्वाहा दीपं स्वाहा धूपदीपाय नमो नमः। टमाटर टांगे। लोड बढ़िया। अच्छा ना मध्ये महालक्ष्मीभ्यो नमो नमः। हस्ते बिल्वपुष्पं ध्यायति। ओम भूर्भुवः स्वः। श्री यज्ञपुरुषाय भवत महापुरुषाय अमृत नैवेद्यं स्वाहा। अमृत पश्चनमस्ति स्वाहा। ओम प्राणाय स्वाहा, अपनाय स्वाहा, ध्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। ओम भूर्भुवः स्वः महापुरुषाय अमृत नैवेद्यं समर्पणमस्तु। अमृत नैवेद्यं हरिधन्ति समर्पयामि। जलधार दत्तं कुजन वस्त्रप्रदूषं घोषं विश्वविशनाय चण्ड नैवेद्यं स्वाहा। विश्वविशनाय चण्ड नैवेद्यं हरिधन्ति समर्पयामि। जलधार दत्तं कुजन वस्त्रप्रदूषं घोषं पंचारं देवध्यानप्रदूषणाय नमः। फिर आज स्टैंड करें। ঘন্টাটি বাড়া। স্বামী জয় জগদীশ धन जन तन मन सब कुछ तेरे ते हो मेरे मैं हूँ तेरे। ओम जय जग। ପୁଷ୍ପାଞ୍ଜଳି ଦେବନି। ତାଙ୍କୁ ଦଉନ ଟିକେ ଟିକେ ପିଲା। ଆଜ୍ଞା। ଦିଅ ସମାଜ ଏଇ ଦେବ ପତ୍ର।